अथ श्री शनि अष्टोत्तरशतनाम स्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठापत्नीसमेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत। जय सर्ववरप्रद, जय नित्य निराधार, जय विश्वम्भराव्यय, जय विश्वैकवन्देश, जय नागेन्द्रभूषण, जय गौरीपते शंभो, जय चन्द्रार्थशेखर, जय कोट्यर्कसङ्कास, जयानन्तगुणाश्रय, जय भद्रविरूपाक्ष, जयाचिन्त्य निरञ्जन, जयनाथ कृपासिन्धो, जय भक्तार्तिभञ्जन, जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः, सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरम्। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा, नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले, सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाठ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शम्भो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्थशेखर जय कोट्यर्कसंकाश जयानंत गुणाश्रय जय भद्र विरूपाक्ष जयाचिन्त्य निरंजन जयनाथ कृपा सिंधो जय भक्तार्तिभंजन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शंकर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाठ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शंकर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने। विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं। ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चंद्रार्थशेखर जय कोट्यर्कसंकाश जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाठ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वंभराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहे प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाढ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले। सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं। प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। अथ प्रदोषस्तोत्रम्। श्रीगणेशाय नमः। जय देव जगन्नाथ जय शंकर शाश्वत जय सर्वसुराध्यक्ष जय सर्वसुरार्चित जय सर्वगुणातीत जय सर्ववरप्रद जय नित्य निराधार जय विश्वम्भराव्यय जय विश्वैकवन्देश जय नागेन्द्रभूषण जय गौरीपते शंभो जय चन्द्रार्थशेखर जय कोट्यर्कसङ्कास जयानन्तगुणाश्रय जय भद्रविरूपाक्ष जयाचिन्त्य निरञ्जन जयनाथ कृपासिन्धो जय भक्तार्तिभञ्जन जय दुस्तर संसार सागरोत्तारण प्रभो। प्रसीद मे महादेव संसारार्तस्य विद्यतः सर्वपापक्षयं कृत्वा रक्ष मां परमेश्वर। महादारिद्र्यमग्नस्य महापापहतस्य च महाशोकनिविष्टस्य महारोगातुरस्य च ऋणभारपरीतस्य दह्यमानस्य कर्मभिः ग्रहै प्रपीड्यमानस्य प्रसीद मम शङ्कर। दारिद्र्यपार्थयेद्वेवं प्रदोषे गिरिजापतिम् अर्थाठ्यो वाथ राजा वो प्रार्थवे देवमीश्वरं। दीर्घायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः मामस्तु नित्यमानन्दः प्रसादात् तव शङ्कर। शत्रवः संक्षयं यान्तु प्रसीदन्तु मम प्रजा नश्यन्तु दस्यवो राष्ट्रे जनः सन्तु निरापद। दुर्भिक्षमरिसन्तापाः समं यान्तु महीतले सर्वसस्य समृद्धिश्च भूयात् सुखमया दिशः। एवमाराधयेद्वेवं पूजान्ते गिरिजापतिं ब्राह्मणान् भोजयेत् पश्चात् दक्षिणाभिश्च पूजयेत्। सर्वपापक्षयकरी सर्वरोगनिवारिणी शिवपूजा मया ख्याता सर्वाभीष्टफलप्रदा। इति प्रदोषस्तोत्रं सम्पूर्णम्।